अथ षष्ठोऽध्यायः श्री सद्गुरुर्वाच पशुर्मनुष्यैः पक्षैः ये च वैष्णवमाश्रिताः ते सर्वे प्रीतिपात्राणि भवेयुः श्रीपतिर्ननु तस्मात् सत्सङ्गमाश्रित्य नित्यं कैङ्कर्यमाचरन् कालक्षेपं यः करोति स हि बुद्धिमतां वरः आषाढशुक्ले एकादश्याम् आगता बहवो जनाः यात्रिका दूरदेशाद्वै कर्तुं विठ्ठलदर्शनं महोत्सवे समाप्ते अपि गते बन्धुजनेऽपि च तत्रैव बालिका काचित् तिष्ठन्ति प्ररुरोदः बालिको वाच श्रीविठ्ठल कृपा सिन्धो भक्तरक्षका केशवा प्रपन्नां पाहि मां देवा शरणागत वत्सला न मे माता पिता चैव न च भ्राता न बन्धवः तस्मात् त्वमेव सर्वस्वम् अबलाय मम प्रभो दीनाय मयि कारुण्यं कृत्वा दीनजनप्रिया दास्यं देहि दया सिन्धो सन्निधाने तवैव हि काहानिस्तव गोविन्द साक्षाल्लक्ष्मीपतेः प्रभोः अनाथायाश्च दीनाय मम संरक्षणे कृते वैष्णवैः कीर्तितं श्रुत्वा तव माहात्म्यमद्भुतम् आगतास्मि च विश्वासात् अनन्यगतिः अच्युता तस्मात् स्वीगुरु गोविन्द तव दासीम् इमां जनां प्रपन्नां रुक्मिणीं पूर्वम् यथा पालितवासि श्री सद्गुरुर्वाच एवं प्रसारितकरां बाष्पाकुलविलोचनां बहुधा प्रणवन्ति च नामदेवो ददर्शतां सान्त्वयन् गृहमानीय नामदेवो महामनः पुत्री भावेन वात्सल्यात् पोषयामास वै जनाम् अचिरेणैव कालेन समुपस्थित यौवना जनापि विठ्ठले तस्मिन् प्रेमभावं चकारसा वक्षस्थलं विशालं च प्रसन्नवदनाम्बुजं मुहुस्तस्य विलोकेशा चकमे पुरुषोत्तमं विठ्ठलोऽपि च तां दृष्ट्वा जनां सर्वाङ्गसुन्दरीं प्रेमभावेन संयुक्त्वाम् अश्वस्थ हृदयोऽभवत् कदाचिद् नामदेवेऽपि नामकीर्तनतन्मये सञ्जाता महती वृष्टिः झञ्झामारुतसंयुता नामदेवस्य भवनं विशीर्णम् अभवत् तदा उवाह शिरसा देवः पतिष्यन्तीं च भित्तिकाम् अर्धरात्रे महात्मापि समाप्ते नामकीर्तने आगत्य च गृहद्वारं ददर्शे करुणानिधिं कोटिविद्युत्समाकारं पीताम्बरधरं प्रभुं गृहभित्तिं वहन्तं च कृष्णं कारुण्यसागरं वर्षधाराभिषिक्ताङ्गं वनमालाधरं हरिं देवं भक्तपराधीनं पाण्डुरङ्गं विलोक्य सः आश्चर्यचकितः प्रेम्णा तम् आनीय गृहान्तरं सान्त्वयन् पूजयामास भक्तश्रेष्ठो यथाविधि एवञ्च भोजनं कृत्वा भक्तेन सह माधवः असमाप्ते महावर्षे शिष्ये तत्रैव सादरं गृहकृत्याणि सर्वाणि कृत्वा च त्वरया जना अन्तर्गृहे क्वचित् शेते भगवद्विरहाकुला
निद्रांगतेषु सर्वेषु बंधुषु श्रीपति स्वयं उपागत्य जनां प्रेम्णा रन्तु कामसमाह्वयत् तयारे मे विशालाक्ष्या प्रियया भगवान् हरिः तोषयामास तां देवीं विलासैर्विविधैः प्रभुः एवं चतुर्थया मे तु भगवान् भार्यया सह शयनात् स्वयमुत्थाय गृहकृत्यं चकार सः तयैव भ्रामयन् यन्त्रं तण्डुलांश्चूर्णयन् प्रभुः चक्रे सरससल्लापं रसिको रसनायकः अनयोः प्रेमभावं तं जानन् भक्तशिखामणिः अवाव परमानन्दं महात्मा जनको यथा नामदेवस्य माता तु तम् अविज्ञाय माधवं सल्लापं कुरुशेकेनेति अपृच्छत् कुपिता जनां सहसा जननीं गत्वा नामदेवस्य सम्भ्रमं सान्त्वयामास सानन्दम् उक्त्वापि प्रणयं तयोः सहसान्तर्दधे देवः सत्यकामश्रियः पतिः जनार्दनो जगन्नाथो जनाभाग्यविवर्धनः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः जय बोलो पंडरीनाथ महाराज की जय। इति श्री श्री कृष्ण प्रेमी महाप्रभु विरचिताय श्री वैष्णव संहितायाम् अष्टम भागे श्री जनादेवी चरितम् नाम षष्ठोऽध्यायः। जय बोलो प्रेमी केंद्र सद्गुरुनाथ महाराज की जय।